गणादीन् पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वारः परतरः अर्थेन्दुरसितं तारेण रुद्धम् एतत्तव मनस्वरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् इन्दुरुत्तररूपम् नादः सन्तानम् नादः सन्तानम् सगुंहिता सन्धिः शैषा गणेश विद्या गणक ऋषिः ऋचित्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमो नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रथं च वरदं हस्तैर्बिभ्राणं मूषिकध्वजं रक्तं लम्बोदरं शूर्पकर्णको रक्तमाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्त्यानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूजन्य दृष्ट्या तो प्रकृतेः पुरुषात् परम् एवं ध्यायन्ति यो नित्यं स योगी योगिनां वरः ॐ नमो प्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रथं च वरदं हस्तैर्बिभ्राणं मूषिकध्वजं रक्तं लम्बोदरं शूर्पकर्णको रक्तमाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्त्यानुकम्पितं देवं जगत्कारणमच्युतम् ఆవిర్భూజం దృష్ట్యాసో ఇట్లా అందరికి ఇవ్వండి మా అందరు తాకి అట్లా ఇచ్చేసేయండి అట్లా అందజేయండి ఏవం ధ్యాయంతి యో నిత్యం స యోగి యోగినాం వరః నమో ప్రాతపతయే నమో గణపతయే నమః ప్రమథపతయే ఆకులు ఆకు ఉంటుంది జాగ్రత్తగా నిదానంగా తీయాలి నమో ప్రాతపతయే నమో గణపతయే నమః ప్రమథపతయే నమస్తే అస్తు లంబోదరాయ एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद स भूमिं विश्वतो भृत्वा अत्यतिष्ठत्तशाङ्गुलं पुरुषमेवेदकं सर्वम् यद्भूतं यच्च भव्यम् उदाम्रतत्त्वस्येषाणः यत्नेनातिरोहति एतावानस्य महिमा अतोऽध्यायागुश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोऽर्थबुधैः पुरुषः पादोऽस्येहा भवात् पुनः ततो विश्वं व्यक्रामत् शासनानशने अपि तस्माद्विराडजायत विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चाद्भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यो ग्रीष्मयुग्मशरद्धविः सप्तास्यासन् परिधयः त्रिसप्तसमिधकृताः देवादित्यज्ञं तन्वानाः अवक्षन् पुरुषं वसुं तयज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमकृतः तेन देवा अयजन्त साध्यारुषयज्ञे तस्माद्यज्ञात् सर्वहुतः ऋतः सामाधिजग्निरे छन्दामोऽधिजग्निरे तस्मात् यजुस्तस्मादजायत तस्मादश्वा अजायन्त एकेशो भजायतः गावो हजग्निरे तस्मात् जाताः जावयः यद्गुरुसंयतदुः कथिताप्यकल्पयन् मुखं किमश्च
खड्गो बाहु कावोरूपादामुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः पूर्वोदरस्मिन् यद्वैश्यः पद्म्यामो शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणात् वायुरजायत नाभ्या आसीदन्तरिक्षो शीर्ष्णोऽभ्योऽसमवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रात् तथा लोक